ब्रह्मदेवानां पदविक्कमेनात् प्राणाः श्रेणागुध्रानागौ चतुर्वनानां चेदेरे पुनर्ब्रह्ममावाहयामि स्थापयामि पूजयामि अभिमुखे करोमि कलिनं मुद्रण्डि अक्षन्तल कलशमीद वेणुजलं पर्लेदे ओम इदं विष्णुं चक्रमेः त्रयदाः निवेदन्तं मूढस्य मापाद्रेः विष्णुमावाहयामि मुलक्षरक्षतुल्येण्डि लक्ष्मी हिरण्यवर्णां वर्णितवर्णाः रजतत्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो माभगादा मवागजातवेद लक्ष्मीः मुनभगामिनीं यस्यां रञ्जा विन्द्यायङ्गामस्याः वरुषानगौन्द्री महालक्ष्मीने नमः जायामि मलिकलक्ष्मी नक्षत्रवेन्दी काद्रुद्राय प्राचेतसेः मृष्टमाय इदब्ददेवोजेम शन्तकं रुद्रमावाहयामि स्थापयामि पूजयामि मलिर्नक्षत्रवेन्दी गौरी ममाय सलिलानिरक्षेकपदे जाजौष्पदे अष्टापदेन भवदेव भूषितकस्त्राक्षर परमे व्यामन्न गौरीमावाहयामि स्थापयामि पूजयामि उदकं नीलुजल्लेन कलशमीद हस्तयाज्ञं समर्पयामि पादयोः पुष्पं पादयोः वाद्यं समर्पयामि पादयोवाद्यं समर्पयामि हस्तयाज्ञं समर्पयामि आजमनीयं समर्पयामि पस्पु कुङ्कुमरुवेण्डि हरिद्राचूर्णं समर्पयामि ऐरेन्द्रवारो गन्धपुष्पनिहारद्रस्य कुण्डलीकारुद्रस्याः गृहाय मे हरिद्राचूर्णं समर्पयामि गन्धान्दारगन्धद्वारान्तरारशान्तपुष्टाङ्गरेश्वरे गन्धर्वभूतानाः स्वामी वक्वे श्रीयन्द्री श्री गन्धान्दारयामि अलङ्कराद्यमक्षितां समर्पयामि श्री महालक्ष्मी महाकाली महास्वरूपिणी महालक्ष्मीने नमः अरे किंద దీపం దూరు గాల్తారు ओम नमो प्रकृते नमः ओम विकृते नमः ओम विद्याय नमः ओम सर्वभूताहितप्रदाय नमः ओम श्रद्धे नमः ओम विभूत्ये नमः ओम सुरभ्ये नमः परमात्मकाय नमः ओम वाजे नमः ओम पद्मालयाय नमः ओम सुजये नमः ओम स्वहाय नमः ओम सदाय नमः ओम धन्याय नमः हिरण्यने नमः लक्ष्मीने नमः नित्यपुष्टे नमः विभवरिण्ये नमः आदित्ये नमः दीप्ताय नमः वसुदाय नमः वसुधारणे नमः ओम कमलाय नमः कान्ताय नमः क्षमाय नमः क्षीरोदम्बवाय नमः अनगाय नमः ओम हरिवल्लभाय नमः अशोकाय नमः ओम अमृताय नमः ओम मुक्ताय नमः ओम लोकशोकविनाशिने नमः धर्मनिलयाय नमः ओम करुणाय नमः ओम लोकमात्रे नमः पद्मप्रियाय नमः ओम पद्माक्षिणे नमः पद्मसुन्दरे नमः पद्मोदराय नमः रमाय नमः पद्ममालाधराय नमः देवे नमः पद्मगन्धने नमः ओम पुण्यगन्धाय नमः सुप्रसन्नाय नमः प्रसादामुखे नमः प्रभवाय नमः चंद्रवदनाय नमः चंद्रधवदने नमः चतुर्भुजाय नमः ओम इंदिराय नमः इंदुशीतलाय नमः अहल्लाजने नमः पुष्टे नमः सत्ये नमः ओम निमलाय नमः विश्वाजनिन्ये नमः तुष्टे नमः दारिद्र्यंसुने नमः ओम देवे नमः सर्वपदवारणे नमः नवदुर्गाय नमः महाकाल्ये नमः ब्रह्मा विष्णु शिवात्मकाय नमः त्रिकालज्ञ संपन्नाय नमः भुवनेश्वराय नमः भुवनेश्वराय नमः लीलादेवे नमः गोदादेवे नमः अनंताय नमः गरुडाय नमः विश्वक्षेणाय नमः परांकुशाय नमः श्रीमते नमः रामानुजाय नमः ओम नमो नारायणाय नमः वेंकटेश्वर स्वामी ओम नमो नारायणाय नमः ओम केशवाय नमः ओम नारायणाय नमः मधुसूदनाय नमः गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः ओम वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः कृष्णाय नमः नमो नारायणाय नमः नमो नारसिंहाय नमः ओम महासिंहाय नमः दिव्यसिंहाय नमः ओम महाबलाय नमः उग्रसिंहाय नमः महादेवाय नमः ओम स्तंभजाय नमः उग्रालोचनाय नमः चोरउद्राय नमः सर्वाद्भुताय नमः श्रीमते नमः योगानंदाय नमः त्रिविक्रमाय नमः ओम हराय नमः कोलाहलाय नमः ओम चक्रणे नमः विजयाय नमः जयवर्धनाय नमः पंचाननाय नमः ओम परब्रह्मणे नमः अघोराय नमः घोरविक्रमाय नमः ज्वालामुखाय नमः ज्वालमालने नमः
महाज्वालाय नमः महावृभवे नमः ओम जटालाक्षाय नमः सहस्राक्षाय नमः दुर्निदीक्षाय नमः प्रतापने नमः प्राज्ञाय नमः चंडगोपने नमः सदाशिवाय नमः हिरण्यगंसने नमः दैत्यदांजनाय नमः गुणभद्राय नमः बलभद्रकाय नमः ओम सुभद्रकाय नमः ओम करलाय नमः विकलाय नमः सर्वकारदाय नमः ओम शिशुमाराय नमः त्रिलोकात्मने नमः ईशाय नमः सर्वेश्वराय नमः विभवे नमः भैरवाडिम्बराय नमः दिव्याय नमः अच्युताय नमः कवगे नमः माधवाय नमः अधोक्षराय नमः अक्षराय नमः सर्वाय नमः वनमालिने नमः वरप्रदाय नमः विश्वम्भराय नमः अद्भुताय नमः ओम भव्याय नमः श्री विष्णुवे नमः पुरुषोत्तमाय नमः अनगवस्त्राय नमः नगवस्त्राय नमः सूर्याज्योतिने नमः सूर्येश्वराय नमः सहस्रभागवे नमः सर्वज्ञाय नमः सर्वासिद्धिप्रदायकाय नमः भद्रदुष्टाय नमः भोजनकाय नमः महानंदाय नमः परदपाय नमः सर्वमंत्रकरूपाय नमः सर्वयंत्रविदारकाय नमः ओम अव्यक्ताय नमः भक्तवत्सलाय नमः शरणागतवत्सलाय नमः उदारजित्ने नमः पुण्यात्मने नमः दंडविक्रमाय नमः वेदाजुने नमः ओम भगवते नमः परमेश्वराय नमः श्रीवत्सकाय नमः श्रीनिवासाय नमः जगत्फलाय नमः जगन्नाथाय नमः महागाय नमः देवरत्ने नमः परमात्मने नमः परंज्योतिने नमः ओम निर्गुणाय नमः ओम मुखकेसराय नमः पररत्नाय नमः परंदामने नमः श्री पद्मादलवेल मंगतमेत वेंकटेश्वर स्वामिनः नानाविध परिमलपत्राः पुष्पाणि समर्पयामि। धूमाग्रहवया दीपाराधने तो यार का धूमाग्रहवयामि एवं यत्कुरुजं वेदो गतजाव्या कल्पयन्नोऽहमकं गमस्तको बाहुकारूपादावच्चेत ब्राह्मणो मुखमादेतु बाघोराजन्या कृताः धूमाग्रहवयामि। धूमाग्रहवयामि यत्पुरुषं वेदो गतजाव्याः कल्पयन्नोऽहमकं गमस्तको बाहुकारूपादावच्चेत ब्राह्मणो मुखमादेतु बाघोराजन्या कृताः धूमाग्रहवयामि। दीपम् ఒక్క నిమిషం కెమెరా పూలదండ ఇది ఎవరిది అది వాళ్ళది వదిలే మనకెందుకు అది ఏంది నార్మల్ తీసిందే ఇది కాదు ముందు జాగా ఫిక్స్ చేసుకునే ఇంకా బాబు టీవీ నైన్ प्रबोधिनेन्द्रियं देवीन्द्रपुष्पीरुमा देवीजुष्टुता कांसोस्फिताकारां महार्दाञ्जलगिन्द तर्पयन्देहें पद्मस्थिते पद्मवर्णेद्वामयवक्त्वये श्रियं सहस्रशेवरुजहादगस्त्रादगस्प्रभाहादु स्वभूमिं विश्रुतवामुद्वाहाक्षतिष्ठत्याङ्गुलं प्रदेवेदगुन्दलमा తమ్ముళ్ళు
అన్నా ఏంటిది ఏముంది పోతావు ఎవరు చల్ అరే ఇదరేందుకు మీరేమేం చేసుకున్నా మారిన ప్లేస్ ఫిక్స్ చేసుకోవాలి నాకేమద్దు 2 కొబ్బరికాయలు కొట్టేసారు కొబ్బరికాయలు కొట్టేసారు కొట్టి అన్న అది ప్రసాదం ప్రజలు నెత్తి మీద కొడదాం. అందులో కాలే కొట్టలేదు ఒక 10 నిమిషాలు ఉన్నది. బ్యాక్గ్రౌండ్ సెల్ ఫోన్ 20 minutes ఉంది. ఇప్పుడే బయట నుంచి 12. ఆన్లైన్ రెడీ నిలబెట్టి గేట్ అవుతాను ఉండాలి మోదీ మధ్యాహ్నం Please subscribe Yup Entertainment. Yup Entertainment, please subscribe. Thank you. Thank you.